उचेते ब्राह्मणो समकमासे बाहुरा जन्यः कृतः ऊरु तदस्या वैश्यः पद्भ्यांगं शूद्रो अजायत चंद्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायश्च प्राणश्च मुखाद्धग्निरजायत नाभ्या आसि दन्दायक्षगुं शेषणो देवो समर्तत पद्भ्यां भूमिर्दिशा श्रोत्रा तथा लोकान् अकल्पयन्ना यत्पुरुषेण हविखा देवा यज्ञमतन्व तपसन्तोषासीदाज्य ग्रीग्मासरद्धभिः सप्तस्यासन् परिधय स्त्रीः सप्तसमिदः कृताः देवाज्ञं तन्नवाना अवधनं कुरु खं पशुं वा जिग्नेन जिज्ञमय जन्त देवास्तानि धर्मानि प्रमाण्या सन्नाति हनाकं महिमानः स चन्द्र पूर्वे साध्याः सन्ति देवाः नमः संभवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च शुद्धोदक्षिणानं समर्पयामि शुद्धोदक्षिणानान्ते आत्मनीयं जलं समर्पयामि